दशकम् 18 पृथुचरित्रमु। जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नामा तद्दोषव्यथितमतिः स राजवर्यः त्वत्पादे निहितमनावनं गतोऽभूत्। पापोऽपि क्षितितलपालनाय वेनः पौराद्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययं न्यरौत्सीत्। सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ सलभदसामनायिवेनः। तन्नासात्खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथिताददोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासि। विख्यातपृथुरिति तापसोपदिष्टैः सूताद्यै परिणुतभाविभूरिवीर्यः वेनार्त्या कबलितसम्पदं धरित्रीम् आक्रान्तां निजधनुषा समामकार्षीः। भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवाद्यै समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनूमदूदुहस्त्वम्। आत्मानं यजति मुखैस्त्वयि त्रिधामन् आरब्धे सततमवाजिमेधयागे स्पर्धाळुः शतमखयेत्यनीचवेषोः हृत्वा स्वं तव तनयात् पराजितोऽभूत्। देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे कृतोः समाप्तौ साक्षात् त्वं मधुरिपुमैक्षदा स्वयं स्वम्। तदत्तं वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्तं मुनिनिवहं हितानि शंसन् ऐक्षिष्टासनकमुखान् मुनीन् पुरस्तात्। विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन्।